ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र त्रयोविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयोविंशे पाठे तत्र सर्वादौ तावत् सम्यञ्चम् आचष्टे समीचयति इति रूपं पठितम्। अस्य लुङादिषु नाम अन्येषु लकारेषु अपि रूपाणि उक्तानि। लुङि च तत्र सम्यचिचत् समि अचिचत् इति इकोसवर्णशाकले सरस्वतीविकल्पेन ह्रस्वः दृष्टः। ततः तिर्यञ्चमाचष्टे तिराययति इति तिरायि इति धातोः रूपाणि पठितानि। अत्र सिद्धान्ताः पठिताः यत् अञ्चतेष्टिलोपेन अपहारेऽपि बहिरङ्गत्वेन असिद्धत्वात् तिरसस्तिरिः असिद्धवदत्राभादिति चिणो लुङ्न्यायेन प्रथमटिलोपः असिद्धः। अतः पुनष्टिलोपो न अङ्गवृत्तपरिभाषया वा। चङि अग्लोपित्वात् उपधारस्वो न अतितिरायत् इति तत्र उक्तम्। ततः सध्रञ्चमाचष्टे सध्राययति इति पठितम्। अस्य लुङि अससध्रायत् इति पठितं। ततः विश्वद्रञ्चम् आचष्टे इत्येतस्मिन् अर्थे तत्र विद्रायि इति विश्वद्रायि इति धातोः विश्वद्राययति इति इत्यादीनि रूपाणि उक्तानि। पुनश्च मूले यद् रूपं दत्तम् अविविश्वद्रायत् इति इमानि अपि रूपाणि तत्र साधितानि। ततः देवद्रञ्चम् आचष्टे इत्येतस्मिन् अर्थे देवद्राययति इति लडादिषु रूपाणि उक्तानि। मूले अधिदेवद्रायत् इति लुङः रूपम् आदायापि सर्वाणि रूपाणि अस्माभिः लृङान्तानि सर्वाण्यपि अत्र उक्तानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। विश्वद्रञ्चमिति विश्वक् अच इति स्थिते विश्वक्देवयोश्चटेरद्रञ्चतावप्रत्यये इति विश्वक्शब्दटेरद्र्यादेशे टेः इत्यचो धातोर्लोपे विश्वद्रि इति स्थिते वृद्धौ आयादेशे विश्वद्रायि इति अणन्ताल्लटि विश्वद्राययति इति रूपम्। देवद्रञ्चमिति देवशब्दस्य टेरद्र्यादेशे देवद्रायति इति सिद्धवत्कृत्य लुङ्याः अधिदेवद्रायदिति अतितरायदितिवद्रूपम् इति एतावत् पर्यन्तः भागः गते पाठे अस्माभिः पठितः व्याख्यायाः। अयम् अस्मत्क्रमे त्रयोविंशः पाठः अस्य नामधातुप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् तिङन्ते नामधातुप्रकरणस्यास्य अस्मत्क्रमे अग्रिमः 24तमः पाठः अधुना आरब्धो भवति। तत्र किं कथयन्नस्ति अग्रे व्याख्याता मूलकारो वा इति द्रष्टव्यं। कथयति आददद्रायदिति मूले उक्तवान् खलु। अदद्र्यञ्च्यम् आददद्रायत् सम्यक् व्याख्याता कथयति सर्वनामत्वात् अदस्य शब्दस्य टेरद्र्यादेशः एवं खलु वा न वा। केन विश्वक्देवयोश्चटेरद्रञ्चतावप्रत्यये तत्र सर्वनामसम्बन्धोऽपि वर्तते अनुवृत्त्यादिवशात् टेरद्र्यादेशः। तर्हि का स्थितिः जायते। तत्र अदस् इत्यत्र
अदस् अञ्च् अदस् अच् इ इति खलु स्थितिः भवति। अतः आदौ प्रकृते आम् टेरद्र्यादेशे सति अदस् इति टिभागः अस्ति खलु, अस्य अदस् इत्यत्र अस् इति टिभागः अस्ति खलु, अस्य अद्र्यादेशः अद् अद्रि अदद्रि इति जायते। अदद्रि अच् इ, अच् इत्यस्य टेर्लोपः अदद्रि इ व्याख्याता कथयति तदाद्यत्वे सत्येव उत्वमत्वे इति पक्षे इदम् कथयति। पुनः पठामः। सर्वनामत्वात् अदशब्दस्य टेरद्र्यादेशः तदाद्यत्वे सत्येव उत्वमत्वे इति पक्षे इदम् अदस्य शब्दात् विभक्तेः लुकारुप्तत्वेन विभक्तिपरकत्वाभावेन त्यदाद्यत्व अप्रवृत्तेः, नाम त्यदाद्यत्वम् अत्र न प्रवर्तते इति भावः। एवं खलु। अत्र मतान्तरमपि अस्ति, तत् पश्चात् पश्यामः। अस्तु, तर्हि अदद्रि इ इत्यवस्थायाम् अचोण्यणिति अदद्रै इ आयादेशः अदद्राय इ अदद्रायि इति अत्र धातुः भवति। अस्य धातोः रूपाणि आदौ वदामः। तर्हि पक्षान्तरम् अत्र यत् चर्च्यमानमस्ति तत् पश्चात् पश्यामः। आदौ लटि परस्मैपदपक्षे रूपाणि पश्यामः। अदद्राययति अदद्राययतः अदद्राययन्ति अदद्राययसि अदद्राययथः अदद्राययथ अदद्राययामि अदद्राययावः अदद्राययामः आत्मनेपदपक्षे। अदद्राययते अदद्राययेते अदद्राययन्ते अदद्राययसे अदद्राययेथे अदद्राययध्वे अदद्रायये अदद्राययावहे अदद्राययामहे। ततः लिटि परस्मैपदपक्षे अदद्राययान् चकार अदद्राययान् चक्रतुः अदद्राययान् चक्रुः अदद्राययान् चकर्थ अदद्राययान् चक्रतुः अदद्राययान् चकार अदद्राययान् चक्र उत्तमपुरुषे अदद्राययान् चकार अदद्राययान् चकर अदद्राययान् चकृव अदद्राययान् चक्रिम बहुलिटि अदद्राययान् बभूव अदद्राययान् बभूवतुः अदद्राययान् बभूवुः अदद्राययान् बभूविथ अदद्राययान् बभूवथुः अदद्राययान् बभूव अदद्राययान् बभूव अदद्राययान् बभूविव अदद्राययान् बभूविम असिलिटि अदद्राययामास अदद्राययामासतुः अदद्राययामासुः अदद्राययामासिथ अदद्राययामासथुः अदद्राययामास अदद्राययामास अदद्राययामासिव अदद्राययामासिम। ततः लुटि नैव लिटि आत्मनेपदपक्षे आदौ वदामः। अदद्राययान् चक्रे अदद्राययान् चक्राते अदद्राययान् चक्रिरे अदद्राययान् चकृषे अदद्राययान् चक्राथे अदद्राययान् चकृड्भे अदद्राययान् चक्रे अदद्राययान् चकृवहे अदद्राययान् चक्रिमहे। ततः लुटि परस्मैपदपक्षे अदद्रायिता अदद्रायितारौ अदद्रायितारः अदद्रायितासि अदद्रायितास्थः अदद्रायितास्थः अदद्रायितास्मि अदद्राययितास्मि अदद्राययितास्वः। पुनः वदामि दोषः जातः। अदद्राययिता अदद्राययितारौ, यतोहि धातुः अदद्रायि इति अस्ति खलु। अदद्राययिता अदद्राययितारौ अदद्राययितारः अदद्राययितासि अदद्राययितास्थः अदद्राययितास्थः अदद्राययितास्मि अदद्राययितास्वः अदद्राययितास्मः आत्मनेपदपक्षे अदद्राययिता अदद्राययितारौ अदद्राययितारः अदद्राययितासे अदद्राययितासाथे अदद्राययिताध्वे अदद्राययिताहे अदद्राययितास्वहे अदद्राययितास्महे। लृटि परस्मैपदपक्षे अदद्राययिष्यति अदद्राययिष्यतः अदद्राययिष्यन्ति अदद्राययिष्यसि अदद्राययिष्यथः अदद्राययिष्यथ अदद्राययिष्यामि अदद्राययिष्यावः अदद्राययिष्यामः आत्मनेपदपक्षे अदद्राययिष्यते अदद्राययिष्येते अदद्राययिष्यन्ते अदद्राययिष्यसे अदद्राययिष्येथे अदद्राययिष्यद्भे अदद्राययिष्ये अदद्राययिष्यावहे अदद्राययिष्यामहे। तथा लोटि परस्मैपदपक्षे अदद्राययतु अदद्राययतात् अदद्राययतान् अदद्राययन्तु अदद्रायय अदद्राययतम् अदद्राययत अदद्रायय अदद्राययतात् अदद्राययतम् अदद्राययत इति मध्यमः।
अदद्राययम् अदद्रायया वा अदद्राययाम इति उत्तमः। आत्मनेपदपक्षे अदद्राययताम् अदद्राययेताम् अदद्राययन्ताम् अदद्राययस्व अदद्राययेथाम् अदद्राययध्वम् अदद्राययै अदद्राययावहै अदद्राययामहि। लुङि तत्र मूले दत्तं खलु आदद्रायत्। सम्यक् तत्रत्यः विचारः पठितः एव, व्याख्यागतः, अतः रूपाणि वदामः। नैव आदद्रायत् इति नैव इति मूले यद्दत्तं तत्तु आदद्रायत् तत्तु लुङः रूपम् अस्ति। वयं क्व प्राप्ताः स्मः, अस्माभिः लोटः रूपम् उक्तम्, इदानीं लङः रूपाणि अग्रे वक्तव्यानि सन्ति। अस्तु अस्तु, लङि परस्मैपदपक्षे आदौ वदामः। आदद्राययत् आदद्राययताम् आदद्राययन् आदद्राययः आदद्राययतम् आदद्राययत आदद्राययम् आदद्राययाव आदद्राययाम। आत्मनेपदपक्षे आदद्राययत आदद्राययेताम् आदद्राययन्त आदद्राययथाः आदद्राययेथाम् आदद्राययध्वम् आदद्रायये आदद्राययावहि आदद्राययामहि इति इमानि लङि रूपाणि भवन्ति। ततः विधिलिङि अदद्राययेत् अदद्राययेताम् अदद्राययेयुः अदद्राययेः अदद्राययेतम् अदद्राययेत अदद्राययेयम् अदद्राययेव अदद्राययेम। आत्मनेपदपक्षे अदद्राययेत अदद्राययेयाताम् अदद्राययेरन् अदद्राययेथाः अदद्राययेयाथाम् अदद्राययेध्वम् अदद्राययेय अदद्राययेवहि अदद्राययेमहि। ततः आशीलिङि परस्मैपदपक्षे अदद्राय्यात् अदद्राय्यास्ताम् अदद्राय्यासुः अदद्राय्याः अदद्राय्यास्तम् अदद्राय्यास्ता अदद्राय्यासम् अदद्राय्यास्व अदद्राय्यास्म। आत्मनेपदपक्षे अदद्राययीषीष्ट अदद्राययीषीयास्ताम् अदद्राययीषीरन् अदद्राययीषीष्ठाः अदद्राययीषीयास्थाम् अदद्राययीषीढ्वम् अदद्राययीषीय अदद्राययीषीवहि अदद्राययीषीमहि। ततः लुङि परस्मैपदपक्षे आदद्रायत् इति मूले पश्यन्तु, रूपं दत्तमस्ति खलु। आदद्रायत् आदद्रायताम् आदद्रायन् आदद्रायः आदद्रायतम् आदद्रायत आदद्रायम् आदद्रायाव आदद्रायाम। आत्मनेपदपक्षे आदद्रायत आदद्रायेताम् आदद्रायन्त आदद्रायथाः आदद्रायेथाम् आदद्रायध्वम् आदद्राये आदद्रायावहि आदद्रायामहि। ततः आशीलिङि परस्मैपदपक्षे अदद्राययिष्यत् अदद्राययिष्यताम् अदद्राययिष्यन् अदद्राययिष्यः अदद्राययिष्यतम् अदद्राययिष्यत अदद्राययिष्यम् अदद्राययिष्याव अदद्राययिष्याम। आत्मनेपदपक्षे अदद्राययिष्यत अदद्राययिष्येताम् अदद्राययिष्यन्त अदद्राययिष्यथाः अदद्राययिष्येथाम् अदद्राययिष्यध्वम् अदद्राययिष्ये अदद्राययिष्यावहि अदद्राययिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। एवं खलु। ततः अग्रे पक्षान्तरम् अत्र किञ्चन वर्तते। कथयति तदाद्यत्व अविषयत्वे उत्वमत्वे स्तः इति मतमाश्रित्य आह अमुमुयञ्चम्। मूले पश्यन्तु, अमुमुयञ्चम् अमुमु आययति अर्थात् अमुमुयञ्चम् आचष्टे अमुमु आययति। कः विशेषः पश्यामः। अदस् अच् इति स्थिते टेरद्र्यादेशे अच् इत्यस्य टेर् लोपे का स्थितिः जाता, अदस् इ।
क्षन्तव्य अदद्रि इ तदेव कथयन् अस्ति अदद्रि इ इति स्थिते अदसोद्रेः पृथङ्मुक्त्वम् इति मते एवं खलु तत्र एतादृशव्याख्याभेदः अस्माभिः शब्दाधिकारे पठितः खलु कथयति इति मते दकारात् अकारयोः नाम अदद्रि इ इत्यत्र दकारात् परतः यः अकारः अस्ति दकारात् अकारयोः दकाररेफयोः किमस्ति इति मते दकाराकारयोः एवं क्षन्तव्यः दकाराकारयोः न दकारस्य अकारस्य च दकाराकारयोः दकाररेफयोश्च दकाराकारौ अपि स्तः दकाररेफौ अपि स्तः च मत्वोत्वयोः कृतयोः अमुमु इ इ एवं खलु अदद्रि इत्यस्य एकः इ अस्ति प्रथम अपरः इ णिचः अस्ति इति स्मरन्तु इ इ इति स्थिते प्रथमस्य इकारस्य णिचि वृद्धौ आयादेशे अमुमु ऐ इ सम्यक् अग्रे कथयति आम् अमुमु आयादेशे अमुमु आयि अर्थात् अमुमु आयि अमुमु आयि इति ण्यन्ताल्लडादिरिति भावः एवं खलु तर्हि ण्यण् कुतः न स्यात् अमुमु आयि इत्यत्र अमुं वायि इति चेत् मुत्वस्य असिद्धत्वान्न यण् इति भावः मुत्वम् असिद्धम् अतः यण् न भवति अतः अमुमु आयि इत्येव अत्र नामधातुः भवति इति भावः एवं खलु अस्य लुङि अपि रूपं तत्र आमुमु आयत् इत्यपि लुङि अपि रूपं दत्तमस्ति ततः पुनः अत्र पक्षान्तरं वर्तते तत्र तद्विषये पश्चात् वयं द्रक्ष्यामः एवं खलु अधुना अत्र रूपाणि वदामः आदौ लटि परस्मैपदपक्षे रूपाणि वदामः अथवा पक्षान्तरं किं कस्मिन् विषये चर्च्यमानमस्ति एकवारं पश्यामः अभ्रमाय किं कथयति अदमु आययति कथयति केचित् अन्त्यसदेशस्य इति मते आमां तन्मतमपि पूर्वमेव पठितमस्ति भवन्तः स्मरेयुः शब्दाधिकारे एवं खलु नाम अदसोद्रेः पृथङ्मुत्वम् अन्त्यसदेशस्य च इति च तत्र विचारः आगतः आसीत् खलु अस्तु तर्हि अत्र अदसोद्रेः पृथङ्मुत्वम् इत्यस्मिन् पक्षे अमुमु आयि इति यः नामधातुः ण्यन्तः लब्धः वर्तते तस्य रूपाणि वदामः तस्य लटि परस्मैपदपक्षे अमुमु आययति अमुमु आययतः अमुमु आययन्ति अमुमु आययसि अमुमु आययथः अमुमु आययथ अमुमु आययामि अमुमु आययावः अमुमु आययामः आत्मनेपदपक्षे अमुमु आययते अमुमु आययेते अमुमु आययन्ते अमुमु आययेथे अमुमु आययध्वे अमुमु आययध्वे अमुमु आययेथे अमुमु आययध्वे अमुमु आयये अमुमु आययावहि अमुमु आययावहे अमुमु आययामहे लिटि तत्रापि परस्मैपदलिटि आदौ तत्रापि क्रीलिटि आदौ अमुमु आययाञ्चकार अमुमु आययाञ्चक्रतुः अमुमु आययाञ्चक्रुः अमुमु आययाञ्चकर्थ अमुमु आययाञ्चक्रथुः अमुमु आययाञ्चक्र अमुमु आययाञ्चकार अमुमु आययाञ्चकर अमुमु आययाञ्चकर अमुमु आययाञ्चकृव अमुमु आययाञ्चकृम भुविलिटि अमुमु आययां बभूव अमुमु आययां बभूवतुः अमुमु आययां बभूवुः अमुमु आययां बभूविथ अमुमु आययां बभूवथुः अमुमु आययां बभूवुः बभूव मध्यमबहुवचने उत्तमे अमुमु आययां बभूव अमुमु आययां बभूविव अमुमु आययां बभूविम असिलिटि
अमुमु आययामास अमुमु आययामासतुः अमुमु आययामासुः अमुमु आययामास मासिथ अमुमु आययामासथुः अमुमु आययामास अमुमु आययामास अमुमु आययामासिव अमुमु आययामासिम। समीचीनं। ततः तत्र आत्मनेपदपक्षे वदामः। अमुमु आययान् चक्रे अमुमु आययान् चक्राते अमुमु आययान् चक्रिरे अमुमु आययान् चक्रुषे अमुमु आययान् चक्राथे अमुमु आययान् चक्रुड्वे अमुमु आययान् चक्रे अमुमु आययान् चक्रुवहे अमुमु आययान् चक्रिमहे। समीचीनं। ततः लुटि परस्मैपदपक्षे अमुमु आययिता अमुमु आययितारौ अमुमु आययितारः अमुमु आययितासि अमुमु आययितास्थः अमुमु आययितास्थ अमुमु आययितासि अमुमु आययितास्थः अमुमु आययितास्थ इति उक्तं खलु। अस्तु, उत्तमे वदामः। अमुमु आययितास्मि अमुमु आययितास्वः अमुमु आययितास्मः। आत्मनेपदपक्षे अमुमु आययिता अमुमु आययितारौ अमुमु आययितारः अमुमु आययितासे अमुमु आययितासाथे अमुमु आययिताद्भे अमुमु आययिताहे अमुमु आययितासाथे अमुमु आययिताहे तास्वहे अमुमु आययितास्महे इति उत्तमपुरुषः। ततः लृटि परस्मैपदपक्षे अमुमु आययिष्यति अमुमु आययिष्यतः अमुमु आययिष्यन्ति अमुमु आययिष्यसि अमुमु आययिष्यथः अमुमु आययिष्यथ अमुमु आययिष्यामि अमुमु आययिष्यावः अमुमु आययिष्यामः। एवं खलु। आत्मनेपदपक्षे अमुमु आययिष्यते अमुमु आययिष्येते अमुमु आययिष्यन्ते अमुमु आययिष्यसे अमुमु आययिष्येथे अमुमु आययिष्यध्वे अमुमु आययिष्ये अमुमु आययिष्यावहे अमुमु आययिष्यामहे। ततः लोटि परस्मैपदपक्षे अमुमु आययतु अमुमु आययतात् अमुमु आययतम् अमुमु आययताम् अमुमु आययन्तु मध्यमपुरुषे अमुमु आयय अमुमु आययतात् अमुमु आययतम् अमुमु आययत अमुमु आययानि अमुमु आययाव अमुमु आययाम। समीचीनम्। आत्मनेपदपक्षे अमुमु आययताम् अमुमु आययेताम् अमुमु आययन्ताम् अमुमु आययस्व अमुमु आययेथाम् अमुमु आययध्वम् अमुमु आययेयि अमुमु आययावहै अमुमु आययामहै। लङि परस्मैपदपक्षे आडजादिनाम् आटश्च आमुमु आययत पुनः वदामि आमुमु आययत् आमुमु आययताम् आमुमु आययन् आमुमु आययः आमुमु आययतम् आमुमु आययत आमुमु आययम् आमुमु आययाव आमुमु आययाम। आत्मनेपदपक्षे आमुमु आययत आमुमु आययेताम् आमुमु आययन्त आमुमु आययथाः आमुमु आययेथाम् आमुमु आययध्वम् आमुमु आययै आमुमु आययावहै आमुमु आययामहै। ततः विधिलिङ्गि परस्मैपदपक्षे अमुमु आययेत् अमुमु आययेताम् अमुमु आययेयुः अमुमु आययेः अमुमु आययेतम् अमुमु आययेत अमुमु आययेयम् अमुमु आययेव अमुमु आययेम। आत्मनेपदपक्षे अमुमु आययेत अमुमु आययेयाताम् अमुमु आययेरन् अमुमु आययेथाः अमुमु आययेयाथाम् अमुमु आययेध्वम् अमुमु आयये अमुमु आययावहि अमुमु आययामहि। ततः आश्रीलिङ्गि परस्मैपदपक्षे अमुमु आय्यात् अमुमु आय्यास्ताम् अमुमु आय्यासुः अमुमु आय्यासम् अमुमु आय्यास्व नैव अमुमु आय्याः मध्यमं वदामि अमुमु आय्याः अमुमु आय्यास्ताम् अमुमु आय्यास्त अमुमु नैव पुनः वदामि अमुमु आय्याः अमुमु आय्यास्तम् अमुमु आय्यास्त अमुमु आय्यासम् अमुमु आय्यास्व अमुमु आय्यास्म इति च उत्तमपुरुषः। आत्मनेपदपक्षे वदामि
अमुमु आययिषीष्ट अमुमु आययिषीयास्ताम् अमुमु आययिषीरन् अमुमु आययिषीष्ठाः अमुमु आययिषीयास्थाम् अमुमु आययिषीढ्वम् अमुमु आययिषीय अमुमु आययिषीया शीवहि अमुमु आययिषीमहि। समीचीनम्। अग्रे लुङ् लकारः भवति, तत्र मूले उक्तं चङ् आमुमु आयत् इति। तत्र परस्मैपदपक्षे आमुमु आयत् आमुमु आयताम् आमुमु आयन् आमुमु आयः आमुमु आयतम् आमुमु आयत आमुमु आयम् आमुमु आयाव आमुमु आयाम। आत्मनेपदपक्षे आमुमु आयत आमुमु आयेताम् आमुमु आयन्त आमुमु आयथाः आमुमु आयेथाम् आमुमु आयध्वम् आमुमु आये आमुमु आयावहि आमुमु आयामहि इति लुङि आत्मनेपदपक्षे रूपाणि भवन्ति। लृङि परस्मैपदपक्षे आमुमु आययिष्यत् आमुमु आययिष्यताम् आमुमु आययिष्यन् आमुमु आययिष्यः आमुमु आययिष्यतम् आमुमु आययिष्यत आमुमु आययिष्यः आमुमु नैव उत्तमपुरुष आमुमु आययिष्यम् आमुमु आययिष्याव आमुमु आययिष्याम। आत्मनेपदपक्षे आमुमु आययिष्यत आमुमु आययिष्येताम् आमुमु आययिष्यन्त आमुमु आययिष्यथाः आमुमु आययिष्येथाम् आमुमु आययिष्यध्वम् आमुमु आययिष्ये आमुमु आययिष्यावहि आमुमु आययिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। समीचीनम्। अग्रे पश्यन्तु, तत्र उक्तवान् खलु अदमु आययतीति कथयति केचिद् अन्त्यसदेशस्य इति मते इदम्। एवं खलु, नाम अन्त्यसदेशस्य एव मुत्वं भवति। तदनुसारं तत्र प्रथमः यः द अस्ति तस्य न भविष्यति किं मुत्वम् इति भावः। एवं खलु, तत्र कथम् अदमु यञ्चम् अदमु आययति इति, नाम तत्र अदमु आययति इत्यादीनि रूपाणि भविष्यन्ति इति भावः। सम्यक्। अत्रापि रूपाणि वदामः। नाम पूर्वापेक्षा मु इत्येव नास्ति, द इति अस्ति तावदेव। नाम पूर्वः मु इति नास्ति, अन्यत् तु सर्वम् अस्ति। एवं खलु। रूपाणि वदामः। अदमु आययति अदमु आययतः अदमु आययन्ति अदमु आययसि अदमु आययथः अदमु आययथ अदमु आययामि अदमु आययाव अदमु आययाम। समीचीनम्। ततः आत्मनेपदपक्षे अदमु आययते अदमु आययेते अदमु आययन्ते अदमु आययसे अदमु आययेथे अदमु आययध्वे अदमु आयये अदमु आययावहे अदमु आययामहे। ततः लिटि परस्मैपदपक्षे क्रीलिटि अदमु आययाञ्चकार अदमु आययाञ्चक्रतुः अदमु आययाञ्चक्रुः अदमु आययाञ्चकर्थ अदमु आययाञ्चक्रतुः अदमु आययाञ्चक्र अदमु आययाञ्चकार अदमु आययाञ्चकर अदमु आययाञ्चकृव अदमु आययाञ्चकृम चकृव चकृम। ततः भूलिटि अदमु आययां बभूव अदमु आययां बभूवतुः अदमु आययां बभूवुः अदमु आययां बभूविथ अदमु आययां बभूवथुः अदमु आययां बभूव अदमु आययां बभूव अदमु आययां बभूविव अदमु आययां बभूविम। असिरिटि अदमु आययामास अदमु आययामासतुः अदमु आययामासुः अदमु आययामासिथ अदमु आययामासथुः अदमु आययामास अदमु आययामास अदमु आययामासिव अदमु आययामासिम। समीचीनं। ततः लिटि अदमु आययां नैव आत्मनेपदपक्षे लिटि इति भावः। अदमु आययां चक्रे अदमु आययां चक्राते अदमु आययां चक्रिरे अदमु आययां चक्रुषे अदमु आययां चक्राथे अदमु आययां चक्रुड्वे अदमु आययां चक्रे अदमु आययां चक्रुवहे अदमु आययां चक्रुमहे। ततः लुटि परस्मैपदपक्षे अदमु आययिता अदमु आययितारौ अदमु आययितारः अदमु आययितासि अदमु आययितास्थः अदमु आययितास्थ अदमु आययितास्मि अदमु आययितास्वः अदमु आययितास्मः। आत्मनेपदपक्षे
अदमु आययिता अदमु आययितारौ अदमु आययितारः अदमु आययितासे अदमु आययितासाथे अदमु आययिताद्वे अदमु आययिताहे अदमु आययितास्वहे अदमु आययितास्महे। ततः लृटि परस्मैपदपक्षे अदमु आययिष्यति अदमु आययिष्यतः अदमु आययिष्यन्ति अदमु आययिष्यसि अदमु आययिष्यथः अदमु आययिष्यथ अदमु आययिष्यामि अदमु आययिष्यावः अदमु आययिष्यामः। आत्मनेपदपक्षे अदमु आययिष्यते अदमु आययिष्येते अदमु आययिष्यन्ते अदमु आययिष्यसे अदमु आययिष्येथे अदमु आययिष्यद्वे अदमु आययिष्ये अदमु आययिष्यावहे अदमु आययिष्यामहे। ततः लोटि परस्मैपदपक्षे अदमु आययतु अदमु आययतात् अदमु आययताम् अदमु आययन्तु अदमु आयया अदमु आययतात् अदमु आययतम् अदमु आययत अदमु आययानि अदमु आययाव अदमु आययाम। समीचीनम्। आत्मनेपदपक्षे अदमु आययताम् अदमु आययेताम् अदमु आययन्ताम् अदमु आययस्व अदमु आययेथाम् अदमु आययध्वम् अदमु आययै अदमु आययावहै अदमु आययामहै। ततः लङि परस्मैपदपक्षे अदमु आययत् अदमु आययताम् अदमु आययन् अदमु आययः अदमु आययतम् अदमु आययत अदमु आययम् अदमु आययाव अदमु आययाम। आत्मनेपदपक्षे अदमु आययत अदमु आययेताम् अदमु आययन्त अदमु आययथाः अदमु आययेथाम् अदमु आययध्वम् अदमु आयये अदमु आययावहि अदमु आययामहि। ततः विधिने परस्मैपदपक्षे अदमु आययेत् अदमु आययेताम् अदमु आययेयुः अदमु आययेः अदमु आययेतम् अदमु आययेत अदमु आययेयम् अदमु आययेव अदमु आययेम। आत्मनेपदपक्षे अदमु आययेत अदमु आययेयाताम् अदमु आययेरन् अदमु आययेथाः अदमु आययेयाथाम् अदमु आययेध्वम् अदमु आययेय अदमु आययेवहि अदमु आययेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे अदमु आय्यात् अदमु आय्यास्ताम् अदमु आय्यासुः अदमु आय्याः अदमु आय्यास्तम् अदमु आय्यास्त अदमु आय्यासम् अदमु आय्यास्व अदमु आय्यास्म। आत्मनेपदपक्षे अदमु आययिषीष्ट अदमु आययिषीयास्ताम् अदमु आययिषीर्न् अदमु आययिषीष्ठाः अदमु आययिषीयास्थाम् अदमु आययिषीढ्वम् अदमु आययिषीय अदमु आययिषीवहि अदमु आययिषीमहि। ततः लुङि तत्र पूर्वं तु आसीत् खलु आममु आयत् इति, परन्तु अधुना आददमु आयत् इति भविष्यति। आददमु आयत् आददमु आयताम् आददमु आयन् आददमु आयः आददमु आयतम् आददमु आयत मूलेपि दत्तमस्ति अस्मिन् पक्षेपि। आददमु मध्यमपुरुषे वदामि आददमु आयः आददमु आयतम् आददमु आयत आददमु आयम् आददमु आयाव आददमु आयाम। आत्मनेपदपक्षे आददमु आयत आददमु आयेताम् आददमु आयन्त आददमु आयथाः आददमु आयेथाम् आददमु आयध्वम् आददमु आये आददमु आयावहि आददमु आयामहि। लृङि आददमु नैव सत्यम् आदमु आयिष्यत् एवं भविष्यति खलु। आदमु आययिष्यत् आदमु आययिष्यत्ताम् आदमु नैव पुनः वदामि लृङि परस्मैपदपक्षे वदामि आदमु आययिष्यत् आदमु आययिष्यताम् आदमु आययिष्यन् आदमु आययिष्यः आदमु आययिष्यतम् आदमु आययिष्यत आदमु आययिष्यम् आदमु आययिष्याव आदमु आययिष्याम। आत्मनेपदपक्षे आदमु आययिष्यत आदमु आययिष्यताम् आदमु आययिष्यन्त आदमु आययिष्यः आदमु आययिष्यतम् आदमु आययिष्यत आदमु आययिष्यम् आदमु आययिष्याव आदमु आययिष्याम इति इमानि रूपाणि अत्र भवन्ति। सम्यक्। अग्रे कः शब्दः स्वीक्रियमाणः अस्ति पश्यामः। भुवं भावयति इत्यस्ति मूले। कथयति भुवम् आचष्टे इत्यर्थे भूशब्दात् णिचि
वृद्ध्यावादेशौ भावी इत्यस्मात् लडिति भावः अबी भवतीति ओफ् व्यञ्जपरे इति इत्त्वं तच्च अस्माभिः पूर्वं पठितमेव अस्ति। ओफ् व्यञ्जपरे इत्यत्र किञ्च अर्थभेदः अस्ति। भावी इति धातुः तत्रापि ण्यन्तः सिद्धः अत्रापि सिद्धः। अतः सर्वाणि अपि रूपाणि तत्र यथा भावयति भावयतः भावयन्ति अथवा अभिभवत् अभिभवताम् अभिभवन् इत्यादीनि अस्माभिः साधितानि तानि सर्वाण्यपि रूपाणि अत्रापि तथैव भवन्ति। परन्तु तत्र सः प्रसङ्गः आसीत् हेतुमण् निच् प्रसङ्गः एवं खलु। अतः तत्र आत्मनेपदपक्षीयाणि रूपाणि नोक्तानि इति अहं चिन्तयामि। एवं खलु उक्तानि यतो हि णिचश्च इत्यपि तत्र स्मृतमासीत् इति। अतः उभयपक्षीयाणि अपि रूपाणि उक्तानि। अतः पुनः अधुना प्रकृते सर्वाणि रूपाणि वक्तव्यानि इति नास्ति। रूपसाम्यम् अस्ति, अर्थभेदः अस्ति। तत्र भावी इति हेतुमण्यन्तः धातुः, अत्र भावी इति तु तत्र नामधातुः भवति इति भेदः अस्ति। समीचीनम्। अग्रे भ्रुवम् अबुभ्रवत् इति कथयति। कथं विग्रहः नाम का विवक्षा? भ्रुवम् आचष्टे भ्रावयति इति भवति लटि। व्याख्याता कथयति अवर्णपरत्वादिपवर्गादिपरत्वाभावात् ओफ् व्यञ्जपरे इति नाम लुङि विशेषः उच्यमानः अस्ति। अस्तु भवतु नाम वयं तर्हि सर्वाणि रूपाणि वदामः। अबुभ्रवत् इति मूले लुङि उक्तं रूपं पुरस्कृत्य तत्र लटि परस्मैपदपक्षे भ्रावयति भ्रावयतः भ्रावयन्ति भ्रावयसि भ्रावयथः भ्रावयथ भ्रावयामि भ्रावयावः भ्रावयामः। ततः आत्मनेपदपक्षे भ्रावयते भ्रावयेते भ्रावयन्ते भ्रावयसे भ्रावयेथे भ्रावयध्वे भ्रावये भ्रावयावहे भ्रावयामहे। ततः लिटि परस्मैपदपक्षे भ्रावयाञ्चकार भ्रावयाञ्चक्रतुः भ्रावयाञ्चक्रुः भ्रावयाञ्चकर्थ भ्रावयाञ्चक्रतुः भ्रावयाञ्चक्र भ्रावयाञ्चकार भ्रावयाञ्चक्र भ्रावयाञ्चकृप भ्रावयाञ्चकृम। ततः भुविलिटि भ्रावयां बभूव भ्रावयां बभूवतुः भ्रावयां बभूवुः भ्रावयां बभूविथ भ्रावयां बभूवथुः भ्रावयां बभूव भ्रावयां बभूव भ्रावयां बभूविव भ्रावयां बभूविम। असिलिटि भ्रावयामास भ्रावयामासतुः भ्रावयामासुः भ्रावयामासिथ भ्रावयामासथुः भ्रावयामास भ्रावयामास भ्रावयामासिव भ्रावयामासिम। आत्मनेपदपक्षे भ्रावयाञ्चक्रे भ्रावयाञ्चक्राते भ्रावयाञ्चक्रिरे भ्रावयाञ्चकृषे भ्रावयाञ्चक्राथे भ्रावयाञ्चकृड्वे भ्रावयाञ्चक्रे भ्रावयाञ्चकृवहे भ्रावयाञ्चकृमहे। समीचीनं। ततः लुटि परस्मैपदपक्षे भ्रावयिता भ्रावयितारो भ्रावयितारः भ्रावयितासि भ्रावयितास्थः भ्रावयितास्थ भ्रावयितास्मि भ्रावयितास्वः भ्रावयितास्मः। आत्मनेपदपक्षे भ्रावयिता भ्रावयितारो भ्रावयितारः भ्रावयितासे भ्रावयितासाथे भ्रावयिताद्वे भ्रावयिताहे भ्रावयितास्वहे भ्रावयितास्महे। ततः लृटि परस्मैपदपक्षे भ्रावयिष्यति भ्रावयिष्यतः भ्रावयिष्यन्ति भ्रावयिष्यसि भ्रावयिष्यत्थः भ्रावयिष्यथ भ्रावयिष्यामि भ्रावयिष्यावः भ्रावयिष्यामः। आत्मनेपदपक्षे भ्रावयिष्यते भ्रावयिष्येते भ्रावयिष्यन्ते भ्रावयिष्यसे भ्रावयिष्येथे भ्रावयिष्यद्वे भ्रावयिष्ये भ्रावयिष्यावहे भ्रावयिष्यामहे। ततः लोटि परस्मैपदपक्षे भ्रावयतु भ्रावयतात् भ्रावयतां भ्रावयन्तु भ्रावय भ्रावयतात् भ्रावयतं भ्रावयत भ्रावयाणि भ्रावयाव भ्रावयामः। आत्मनेपदपक्षे भ्रावयतां भ्रावयेतां भ्रावयन्तां भ्रावयस्व भ्रावयेथां भ्रावयध्वं भ्रावयै भ्रावयावहै भ्रावयामहे। ततः लङि परस्मैपदपक्षे अभ्रावयत् अभ्रावयताम् अभ्रावयन् अभ्रावयः अभ्रावयतम् अभ्रावयत अभ्रावयम् अभ्रावयाव अभ्रावयामः। आत्मनेपदपक्षे अभ्रावयता अभ्रावयेताम् अभ्रावयन्त अभ्रावयथाः अभ्रावयेथाम् अभ्रावयध्वम् अभ्रावये अभ्रावयावहे अभ्रावयावहि अभ्रावयामहे। ततः विधिने परस्मैपदपक्षे भ्रावयेत् भ्रावयेतां भ्रावयेयुः भ्रावयेः भ्रावयेतं भ्रावयेत भ्रावयेयं भ्रावयेव भ्रावयेम। आत्मनेपदपक्षे
भ्रावयेत भ्रावयेयातां भ्रावयेरन् भ्रावयेथाः भ्रावयेयाथां भ्रावयेध्वं भ्रावयेय भ्रावयेमहि भ्रावयेमहि। तथा आशीलिङ्गे परस्मै पदपक्षे भ्राव्यात् भ्राव्यास्तां भ्राव्यासुः भ्राव्याः भ्राव्यास्तं भ्राव्यास्ता भ्राव्यासं भ्राव्यास्व भ्राव्यास्म आत्मनेपदपक्षे भ्रावयीषीष्ट भ्रावयीषीयास्तां भ्रावयीषीरन् भ्रावयीषीष्ठाः भ्रावयीषीयास्तां भ्रावयीषीढ्वं भ्रावयीषीय भ्रावयीषीवहि भ्रावयीषीमहि। ततः लुङि परस्मै पदपक्षे अबुभ्रवत् अबुभ्रवताम् अबुभ्रवन् अबुभ्रवः अबुभ्रवतम् अबुभ्रवत अबुभ्रवम् अबुभ्रवाव अबुभ्रवाम आत्मनेपदपक्षे अबुभ्रवता अबुभ्रवेताम् अबुभ्रवन्त अबुभ्रवथाः अबुभ्रवेथाम् अबुभ्रवध्वम् अबुभ्रवे अबुभ्रवावहि अबुभ्रवामहि इति इमानि अत्र रूपाणि भवन्ति। समीचीनम्। अग्रे किं कथयति? मूले श्रियम् अशिश्रयतु इति, नाम श्रियम् आचष्टे श्राययति। श्री अम् इत्यस्मात् तदेव प्रातिपदिकाधात्वर्थः बहुलमिष्टवच्च इति णिचि श्री इच् श्री श्री इ श्री वृद्धिः अचुङ्यणिति एवं खलु। शै इ आयादेशः शायि इति धातुः भवति। अस्य रूपाणि वदामः। तत्र लटिपरस्मै पदपक्षे श्राययति श्राययतः श्राययन्ति श्राययसि श्राययथः श्राययथः श्राययामि श्राययावः श्राययामः आत्मनेपदपक्षे श्राययते श्राययेते श्राययन्ते श्राययसे श्राययेथे श्राययध्वे श्रायये श्राययावहे श्राययामहे। लिटिपरस्मै पदपक्षे श्राययाञ्चकार श्राययाञ्चक्रुतुः श्राययाञ्चक्रुः श्राययाञ्चक्रथ श्राययाञ्चक्रुतुः श्राययाञ्चक्र श्राययाञ्चकार श्राययाञ्चक्र श्राययाञ्चकृ श्राययाञ्चकृम। भूलिटि श्राययां बभूव श्राययां बभूवतुः श्राययां बभूवुः श्राययां बभूविथ श्राययां बभूवथुः श्राययां बभूव श्राययां बभूव श्राययां बभूविव श्राययां बभूविम। असिरिटि श्राययामास श्राययामासतुः श्राययामासुः श्राययामासिथ श्राययामासथुः श्राययामास श्राययामास श्राययामासिव श्राययामासिम। लुटिपरस्मै पदपक्षे श्राययिता श्राययितारौ श्राययितारः श्राययितासि श्राययिता नैव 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 लिटि आत्मनेपदपक्षे अपि वक्तव्यानि खलु रूपाणि। श्राययाञ्चक्रे श्राययाञ्चक्राते श्राययाञ्चक्रिरे श्राययाञ्चक्रिषे श्राययाञ्चक्राथे श्राययाञ्चक्रिड्वे श्राययाञ्चक्रे श्राययाञ्चक्रिवहे श्राययाञ्चक्रिमहे। ततः लुटिपरस्मै पदपक्षे श्राययिता श्राययितारौ श्राययितारः श्राययितासे श्राययितासि श्राययितास्थः श्राययितास्था श्राययितास्मि श्राययितास्वः श्राययितास्मः आत्मनेपदपक्षे श्राययिता श्राययितारौ श्राययितारः श्राययितासे श्राययितासाथे श्राययिताध्वे श्राययिताहे श्राययितास्वहे श्राययितास्महे। लुटिपरस्मै पदपक्षे श्राययिष्यति श्राययिष्यतः श्राययिष्यन्ति श्राययिष्यसि श्राययिष्यत्थः श्राययिष्यथ श्राययिष्यामि श्राययिष्यावः श्राययिष्यामः आत्मनेपदपक्षे श्राययिष्यते श्राययिष्येते श्राययिष्यन्ते श्राययिष्यसे श्राययिष्येथे श्राययिष्यध्वे श्राययिष्ये श्राययिष्यावहे श्राययिष्यामः। ततः लोटिपरस्मै पदपक्षे श्राययतु श्राययतात् श्राययतां श्राययन्तु श्रायय श्राययतात् श्राययतं श्राययत श्राययाणि श्राययाणि एवं णत्वं भविष्यति। श्राययाव श्राययाम आत्मनेपदपक्षे श्राययतां श्राययेतां श्राययन्तां श्राययस्व श्राययेथां श्राययध्वं श्राययै श्राययावहै श्राययामहै। समीचीनम्। ततः लङि परस्मै पदपक्षे अश्राययत् अश्राययताम् अश्राययन् अश्राययः अश्राययतम् अश्राययत अश्राययम् अश्राययाव अश्राययाम आत्मनेपदपक्षे अश्राययत अश्राययेताम् अश्राययन्त अश्राययथाः अश्राययेथाम् अश्राययध्वम् अश्रायये अश्राययावहि अश्राययामहि। विधिलिङ्गे परस्मै पदपक्षे श्राययेत् श्राययेतां श्राययेयुः श्राययेः श्राययेतं श्राययेत श्राययेयं श्राययेव श्राययेम आत्मनेपदपक्षे श्राययेत श्राययेयातां श्राययेरन् श्राययेथाः श्राययेयाथां श्राययेध्वं श्राययेय श्राययेवहि श्राययेमहि। ततः आशीलिङ्गे परस्मै पदपक्षे श्राय्यात् श्राय्यास्तां श्राय्यासुः श्राय्याः श्राय्यास्तं श्राय्यास्त श्राय्यासं श्राय्यास्व श्राय्यास्म आत्मनेपदपक्षे
श्राययिषीष्ठ श्राययिषीयास्तां श्राययिषीरन् श्राययिषीष्ठाः श्राययिषीयास्तां श्राययिषीढ्वम् श्राययिषीय श्राययिषीवहि श्राययिषीमहि। ततः लुङि परस्मैपदपक्षे अशिश्रयत् अशिश्रयताम् अशिश्रयन् अशिश्रयः अशिश्रयतम् अशिश्रयत अशिश्रयम् अशिश्रयाव अशिश्रयाम। आत्मनेपदपक्षे अशिश्रयता अशिश्रयेताम् अशिश्रयन्त अशिश्रयथाः अशिश्रयेथाम् अशिश्रयध्वम् अशिश्रये अशिश्रयावहि अशिश्रयामहि इति लुङि। लृङि परस्मैपदपक्षे अश्राययिष्यत् अश्राययिष्यताम् अश्राययिष्यन् अश्राययिष्यः अश्राययिष्यतम् अश्राययिष्यत अश्राययिष्यम् अश्राययिष्याव अश्राययिष्याम। आत्मनेपदपक्षे अश्राययिष्यत अश्राययिष्येताम् अश्राययिष्यन्त अश्राययिष्यथाः अश्राययिष्येथाम् अश्राययिष्यध्वम् अश्राययिष्ये अश्राययिष्यावहि अश्राययिष्यामहि। ततः अग्रे किमुच्यते इति पश्यामः। गाम् अजूगवत् खलु लुङि एव कथयनस्य अजूगवत्। वस्तुतः गाम् आचष्टे गावयति इति भवेत् लटि। गोशब्दात् तत्करोदा एवं तत्करोदाचष्टे नैव तदेव प्रातिपदिकात् धात्वर्थः बहुलमिष्टवच्च णिचि इष्टपदभावे सति तत्र अचुण्यणिति वृद्धौ आवादेशे गौ इति जायते खलु गावि इति धातुः जायते। ततः अस्य रूपाणि कथयामि। लटि परस्मैपदपक्षे गावयति गावयतः गावयन्ति गावयसि गावयथः गावयथ गावयामि गावयावः गावयामः। आत्मनेपदपक्षे गावयते गावयते गावयन्ते गावयसे गावयथे गावयध्वे गावये गावयावहे गावयामहे। ततः लिटि परस्मैपदपक्षे गावयाञ्चकार गावयाञ्चक्रतुः गावयाञ्चक्रुः गावयाञ्चकर्थ गावयाञ्चक्रतुः गावयाञ्चक्र गावयाञ्चकार गावयाञ्चक्र गावयाञ्चकृव गावयाञ्चकृव। बहुलिटि गावयां बभूव गावयां बभूवतुः गावयां बभूवुः गावयां बभूविथ गावयां बभूवथुः गावयां बभूव गावयां बभूव गावयां बभूविव गावयां बभूविम। असिलिटि गावयामास गावयामासतुः गावयामासुः गावयामासिथ गावयामासथुः गावयामास गावयामास गावयामासिव गावयामासिम। आत्मनेपदपक्षे गावयाञ्चक्रे गावयाञ्चक्राते गावयाञ्चक्रिरे गावयाञ्चक्रिषे गावयाञ्चक्राथे गावयाञ्चक्रिड्वे गावयाञ्चक्रे गावयाञ्चक्रिवहे गावयाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे गावयिता गावयितारौ गावयितारः गावयितासि गावयितास्थः गावयितास्थ गावयितास्मि गावयितास्वः गावयितास्मः। आत्मनेपदपक्षे गावयिता गावयितारौ गावयितारः गावयितासे गावयितासाथे गावयिताद्वे गावयिताहे गावयितास्वहे गावयितास्महे। ततः लृटि परस्मैपदपक्षे गावयिष्यति गावयिष्यतः गावयिष्यन्ति गावयिष्यसि गावयिष्यत्थः गावयिष्यथ गावयिष्यामि गावयिष्यावः गावयिष्यामः। आत्मनेपदपक्षे गावयिष्यते गावयिष्येते गावयिष्यन्ते गावयिष्यसे गावयिष्येथे गावयिष्यद्वे गावयिष्ये गावयिष्यावहे गावयिष्यामहे। ततः लोटि परस्मैपदपक्षे गावयतु गावयतात् गावयतां गावयन्तु गावय गावयतात् गावयतं गावयत गावयानि गावयाव गावयाम। आत्मनेपदपक्षे गावयतां गावयेतां गावयन्तां गावयस्व गावयेथां गावयध्वं गावयै गावयावहै गावयामहै। ततः लङि परस्मैपदपक्षे अगावयत् अगावयताम् अगावयन् अगावयः अगावयतम् अगावयत अगावयम् अगावयाव अगावयाम। आत्मनेपदपक्षे अगावयता अगावयेताम् अगावयन्त अगावयथाः अगावयेथाम् अगावयध्वम् अगावये अगावयावहि अगावयामहि। विधिलिङि परस्मैपदपक्षे गावयेत् गावयेतां गावयेयुः गावयेः गावयेतं गावयेत गावयेयं गावयेव गावयेम। आत्मनेपदपक्षे गावयेत गावयेयातां गावयेरन् गावयेथाः गावयेयाथां गावयेध्वं गावयेय गावयेवहि गावयेमहि। ततः आशीलिङि परस्मैपदपक्षे
गाव्यात् गाव्यास्तां गाव्यासुः गाव्याः गाव्यास्तं गाव्यास्तगाव्यासं गाव्यास्व गाव्यास्म आत्मनेपदपक्षे गावयीषीष्टगावयीषीयास्तां गावयीषीरन् गावयीषीष्ठाः गावयीषीयास्तां गावयीषीढ्वं गावयीषीय गावयीषीवहि गावयीषीमहि। ततः लुङि परस्मैपदपक्षे अजूगवत् इति रूपं दत्तमस्ति खलु, तदेव द्वित्वाभ्यासकार्यादिकं सर्वं कृत्वा अजूगवत्, तदेव दीर्घः लघुः इत्यादिकं सर्वं भविष्यति। अजूगवत् अजूगवताम् अजूगवन् अजूगवः अजूगवतम् अजूगवत अजूगवम् अजूगवाव अजूगवाम आत्मनेपदपक्षे अजूगवत अजूगवेताम् अजूगवन्त अजूगवथाः अजूगवेथाम् अजूगवध्वम् अजूगवे अजूगवावहि अजूगवामहि। ततः लृङि परस्मैपदपक्षे अगावयिष्यत् अगावयिष्यताम् अगावयिष्यन् अगावयिष्यः अगावयिष्यतम् अगावयिष्यत अगावयिष्यम् अगावयिष्याव अगावयिष्याम आत्मनेपदपक्षे अगावयिष्यत अगावयिष्येताम् अगावयिष्यन्त अगावयिष्यथाः अगावयिष्येथाम् अगावयिष्यध्वम् अगावयिष्ये अगावयिष्यावहि अगावयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे किं कथयति पश्यामः। रायम् अरीरयत् लुङः रूपमेव कथयन्नस्ति। वस्तुतः रायम् आचष्टे इत्येतस्मिन्नर्थे रै इति धातोः णिचि एवं खलु वृद्धौ आयादेशे च रायि इति नामधातुः अत्र सम्पद्यते। तस्य लटि परस्मैपदपक्षे राययति राययतः राययन्ति राययसि राययत्थः राययथ राययामि राययावः राययामः आत्मनेपदपक्षे राययते राययेते राययन्ते राययसे राययेथे राययध्वे रायये राययावहे राययामहे। ततः लिटि परस्मैपदपक्षे राययाञ्चकार राययाञ्चक्रतुः राययाञ्चक्रुः राययाञ्चकर्थ राययाञ्चकृतुः राययाञ्चक्र राययाञ्चकार राययाञ्चकृव राययाञ्चकृम राययाञ्चकृम चकृव राययाञ्चकृव राययाञ्चकृम भूलिटि राययां बभूव राययां बभूवतुः राययां बभूवुः राययां बभूविथ राययां बभूवथुः राययां बभूव राययां बभूव राययां बभूविव राययां बभूविम असिलिटि राययामास राययामासतुः राययामासुः राययामासिथ राययामासथुः राययामास राययामास राययामासिव राययामासिम आत्मनेपदपक्षे राययाञ्चक्रे राययाञ्चक्राते राययाञ्चक्रिरे राययाञ्चकृषे राययाञ्चक्राथे राययाञ्चकृड्वे राययाञ्चक्रे राययाञ्चकृवहे राययाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे राययिता राययितारौ राययितारः राययितासि राययितास्थः राययितास्था राययितास्मि राययितास्वः राययितास्मः आत्मनेपदपक्षे राययिता राययितारौ राययितारः राययितासे राययितासाथे राययिताध्वे राययिताहे राययितास्वहे राययितास्मे। ततः लृटि परस्मैपदपक्षे राययिष्यति राययिष्यतः राययिष्यन्ति राययिष्यसि राययिष्यत्थः राययिष्यथ राययिष्यामि राययिष्यावः राययिष्यामः आत्मनेपदपक्षे राययिष्यते राययिष्येते राययिष्यन्ते राययिष्यसे राययिष्येथे राययिष्यध्वे राययिष्ये राययिष्यावहे राययिष्यामहे। तथा लोटि परस्मैपदपक्षे राययतु राययतात् राययतां राययन्तु रायय राययतात् राययतं राययत राययाणि राययाव राययाम आत्मनेपदपक्षे राययतां राययेतां राययन्तां राययस्व राययेथां राययध्वं राययै राययावहै राययामहे। तथा लङि परस्मैपदपक्षे अराययत् अराययताम् अराययन् अराययः अराययतम् अराययत अराययम् अराययाव अराययाम आत्मनेपदपक्षे अराययत अराययेताम् अराययन्त अराययथाः अराययेथाम् अराययध्वम् अरायये अराययावहि अराययामहि। ततः विधिलिङि परस्मैपदपक्षे राययेत् राययेतां राययेयुः राययेः राययेतं राययेत राययेयं राययेव राययेम आत्मनेपदपक्षे राययेत राययेयातां राययेरन् राययेथाः राययेयाथां राययेध्वं राययेय राययेवहि राययेमहि। ततः आशीलिङि परस्मैपदपक्षे राय्यात् राय्यास्तां राय्यासुः राय्याः राय्यास्तं राय्यास्त राय्यासं राय्यास्व राय्यास्म आत्मनेपदपक्षे
राययीषीष्टराययीषीयास्तां राययीषीरन् राययीषीष्ठाः राययीषीयास्तां राययीषीढ्वं राययीषीय राययीषीवहि राययीषीमहि। ततः लुङि परस्मैपदपक्षे रूपं दत्तमस्ति मूले अरीरयत्। अरीरयत् अरीरयताम् अरीरयन् अरीरयः अरीरयतम् अरीरयत अरीरयम् अरीरयाव अरीरयाम आत्मनेपदपक्षे अरीरयता अरीरयेताम् अरीरयन्त अरीरयथाः अरीरयेथाम् अरीरयध्वम् अरीरये अरीरयावहि अरीरयामहि। ततः लृङि परस्मैपदपक्षे नैव एवम् अराययिष्यत् अराययिष्यताम् अराययिष्यन् अराययिष्यः अराययिष्यतम् अराययिष्यत अराययिष्यम् अराययिष्याव अराययिष्याम आत्मनेपदपक्षे अराययिष्यत अराययिष्येताम् अराययिष्यन्त अराययिष्यथाः अराययिष्येथाम् अराययिष्यध्वम् अराययिष्ये अराययिष्यावहि अराययिष्यामहि। ततः मूले कथयति नावम् अनूनवत् अर्थात् नावम् आचष्टे इत्येतस्मिन् अर्थे नौ एतस्मात् णिचि पर्जन्यवल्लक्षणप्रवृत्त्या वृद्धिः ततः तत्र औ इत्येतस्य आवादेशे सति नाव इ नावी इति धातुः जायते। अस्य लटि परस्मैपदपक्षे नावयति नावयतः नावयन्ति नावयसि नावयत्थः नावयथ नावयामि नावयावः नावयामः आत्मनेपदपक्षे नावयते नावयेते नावयन्ते नावयसे नावयेथे नावयध्वे नावये नावयावहे नावयामहे। ततः लिटि परस्मैपदपक्षे नावयाञ्चकार नावयाञ्चकृतुः नावयाञ्चक्रुः नावयाञ्चकृथ नावयाञ्चकृतुः नावयाञ्चक्र नावयाञ्चकार नावयाञ्चक्र नावयाञ्चकृभ नावयाञ्चकृम भुविलिटि नावयां बभूव नावयां बभूवतुः नावयां बभूवुः नावयां बभूविथ नावयां बभूवतुः नावयां बभूव नावयां बभूव नावयां बभूविव नावयां बभूविम असिलिटि नावयामास नावयामासतुः नावयामासुः नावयामासिथ नावयामासतुः नावयामास नावयामास नावयामासिव नावयामासिम आत्मनेपदपक्षे नावयाञ्चक्रे नावयाञ्चक्राते नावयाञ्चक्रिरे नावयाञ्चकृषे नावयाञ्चक्राथे नावयाञ्चकृड्वे नावयाञ्चक्रे नावयाञ्चकृवहे नावयाञ्चकृमहे लुटि परस्मैपदपक्षे नावयिता नावयितारौ नावयितारः नावयितासि नावयितास्थः नावयितास्थ नावयितास्मे नावयितास्वः नावयितास्मः आत्मनेपदपक्षे नावयिता नावयितारौ नावयितारः नावयितासे नावयितासाथे नावयिताद्वे नावयिताहे नावयितास्वहे नावयितास्महे तथा लृडि परस्मैपदपक्षे नावयिष्यति नावयिष्यतः नावयिष्यन्ति नावयिष्यसि नावयिष्यत्थः नावयिष्यथ नावयिष्यामि नावयिष्यावः नावयिष्यामः आत्मनेपदपक्षे नावयिष्यते नावयिष्येते नावयिष्यन्ते नावयिष्यसे नावयिष्येथे नावयिष्यध्वे नावयिष्ये नावयिष्यावहे नावयिष्यामः ततः लोटि परस्मैपदपक्षे नावयतु नावयतात् नावयतां नावयन्तु नावय नावयतात् नावयतं नावयत नावयानि नावयाव नावयाम आत्मनेपदपक्षे नावयतां नावयेतां नावयन्तां नावयस्व नावयेतां नावयध्वं नावयै नावयावहै नावयामहि ततः लङि परस्मैपदपक्षे अनावयत् अनावयताम् अनावयन् अनावयः अनावयतम् अनावयत अनावयम् अनावयाव अनावयाम आत्मनेपदपक्षे अनावयता अनावयेताम् अनावयन्त अनावयथाः अनावयेथाम् अनावयध्वम् अनावये अनावयावहि अनावयामहि तथा विधिनी परस्मैपदपक्षे नावयेत् नावयेतां नावयेयुः नावयेः नावयेतं नावयेत नावयेयं नावयेव नावयेम आत्मनेपदपक्षे नावयेत नावयेयातां नावयेरन् नावयेथाः नावयेयाथां नावयेध्वं नावयेय नावयेवहि नावयेमहि ततः आशीलिङि परस्मैपदपक्षे नाव्यात् नाव्यास्तां नाव्यासुः नाव्याः नाव्यास्तं नाव्यास्त नाव्यासं नाव्यास्व नाव्यास्म आत्मनेपदपक्षे नावयीषीष्ट नावयीषीयास्तां नावयीषीरन् नावयीषीष्ठाः नावयीषीयास्थां नावयीषीढ्वं नावयीषीय नावयीषीवहि नावयीष्यीमहि ततः लुङि परस्मैपदपक्षे अनूनवत् इति मूले दत्तं खलु अनूनवत् अनूनवताम् अनूनवन् अनूनवः अनूनवतम् अनूनवत अनूनवम् अनूनवाव अनूनवाम आत्मनेपदपक्षे अनूनवता अनूनवेताम् अनूनवन्त अनूनवथाः अनूनवेथाम् अनूनवध्वम् अनूनवे अनूनवावहि अनूनवामहि ततः लृङि परस्मैपदपक्षे अनावयिष्यत् अनावयिष्यताम् अनावयिष्यन् अनावयिष्यः अनावयिष्यतम् अनावयिष्यत अनावयिष्यम् अनावयिष्याव अनावयिष्याम आत्मनेपदपक्षे अनावयिष्यत अनावयिष्येताम् अनावयिष्यन्त अनावयिष्यथाः अनावयिष्येथाम् अनावयिष्यध्वम् अनावयिष्ये अनावयिष्यावहि अनावयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे स्वश्वम् आजष्टे इत्येतस्मिन् विषये विचारः भविष्यति।
तं विचारं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते नामधातुप्रकरणस्यास्य अस्माकं क्रमे एष चतुर्विंशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।